गणेशपुराणं क्रीडाखण्ड पञ्चत्रिंशोऽध्यायः। शमे मन्दारयोर्प्रशंसा। कवच ततस्तुष्टपाशपाणिर्दृष्ट्वा क्लेशं तथतयोः आविरासीन्महातेज दशबाहुविनायकः। किरीटं कुण्डलमालाम् अङ्गदे कटिसूत्रकं बिभ्रत्सर्पोपवीतं च सिंहारूढोऽग्निसन्निभः। पश्यत स्म परामूर्तिं कोटिसूर्यसमप्रभाम् तुष्ट्वतुरुभौ देवं नत्वा बद्धाञ्जलिवुभौ तावोचतुः। विश्वस्य बीजं परमस्य पाता नानाविधानन्दकरस्वकानां निजार्चनेनादृतचेतसां त्वं विघ्नप्रहर्ता गुरुकार्यकर्ता। परात्परस्त्वं परमार्थभूतो वेदान्तवेद्यो हृदयातिगोपी सर्वश्रुतीनां च न गोचरोऽसि। नमामयित्तं निजदैवतं त्वाम् न पाद्मयोनिर्न हरो हरिश्च हरिषडास्यो न सहस्रमूर्धा मायाविनस्तेन विदुस्वरूपं कथं न शक्यं परिनिश्चितुं तत्। तवानुकम्पामहती यदा स्यात् विभुञ्जतः कर्म शुभाशुभं स्वं कायेन वाचा मनसा न मे त्वां जीवंश्च मुक्तो नर उच्यते सः। त्वं भावतुष्टो विदधासि कामान् नानाविधकारतया किलानां संसृत्य कुपारविमुक्तिहेतोर् अतो विभुं त्वां शरणं प्रपद्ये। गणेश उवाच तुष्टोऽहं परया भक्त्या तपसा परमेन च अनया परया स्तुत्या ब्राह्मणो वृणोतं वरान्। कुजन्मनाशकमिदं मम स्तोत्रं पठेत्तु यः त्रिसन्ध्यं च त्रिवारं च सर्वान् कामान् अवाप्नुयात्। षण्मासा जायते विद्या लक्ष्मीर्नित्यजपादपि पञ्चवार जपान्मर्त्यम् आयुरारोग्यमाप्नुयात्। कवच श्रुत्वा गणेशवाक्यं तावोचतो परमादृता। औरवस्य सुतो देव शमीका नाम तच्छुभा। मन्दाराय सुता दत्ता वेदशास्त्रार्थदर्शिने शौनकस्य च शिष्याय धौम्यपुत्राय धर्मिते। उभौ प्रहसितो मोहात् अदृष्ट्वा मार्गे भ्रूशुण्डिनं स च मत्वा निजावज्ञां शशाप परयारुषा। तच्चापाद्वृक्षतां यातो मन्दारशमीकापि सा
तयोश्च माता पितरो शोचन्त वृषदुःखितो आवां च क्लेशितौ देव सर्वेषां न प्रियं कुरु हितयो कुजतां दूरीकुरु शीघ्रं गजानन। गजानन उवाच असम्भाव्ये वरं दास्ये कथं विप्रो कथं वृता करिष्ये भक्तवचनं तस्मात् तुष्टो ब्रुवे वरम् अद्य प्रभृते मन्दारमूलं स्थास्यामि निश्चलः मृत्युलोके स्वर्गलोके मान्योऽयं च भविष्यति मन्दारमूलैर्मे मूर्तिं कृत्वा यः पूजये नरः शमीपत्रैश्च दूर्वाभिस्त्रितयं दुर्लभं भुवि यतः शमीमधिष्ठाय सर्वदाहं स्थिरो मुनि अयमेव वरो दत्तो वृक्षयोरति दुर्लभः भवद्वाक्यानुरोधेन न भ्रूषुण्डे वचोऽन्यथा दूर्भावे तमन्दारो द्वयाभावे शमीमत उभयो स फलं दद्यान्नात्र कार्याविचारणा नानायज्ञैर्न तत्पुण्यं नानातीर्थव्रतैरपि दानैश्च नियमैश्चैव पुण्यं तत्प्राप्नुयान्नरः यत्स्यान्मम शमीपत्रै पूजनेन द्विजोत्तमो नाहं प्रिये धनकनकचयैर्नान्नदानैर्न वस्त्रैर्नानापुष्पैर्न च मणिगणैर्नैव मुक्ताफलैश्च यद्वच्चम्यदलनिचयकृतैः पूजनैर्ब्राह्मणानां मन्दाराणां कुसुमनिचयैः सर्वकालं मुनीन्द्रो यः शमीं प्रातरुत्थाय पश्मेद्वन्देच्च पूजयेत् स सङ्कष्टं च रोगं च न विघ्नं न च बन्धनम् प्राप्नोति मत्प्रसादेन दारान् पुत्रधनानि च पशूनन्यांश्च कामांश्च मुक्तिमन्ते मदाश्रया इदमेव फलं प्रोक्तं मन्दारैरपि पूजने मन्दारमूर्तिपूजाभिरहं गृहगतो भवम् नालक्ष्मीर्न च विघ्नानि नापमृत्युर्न च ज्वरः नाग्निचोरभयं तत्र कदाचिदपि जायते वेदाङ्गविप्रः क्षत्रियो विजयी भवेत् वैश्यस्तु वृद्धिमाप्नोति शूद्रसद्गतिमाप्नुयात् कवच एवमुक्त्वा स्थितो देवो मूले मन्दारकेतदा शमीमूलेऽपि तस्थौ स देवदेवो विनायकः औरवोऽपि सपन्नीकस्तपस्तप्तुं स्थिरोऽभवत् तस्य मूले तपस्तप्त्वा त्यक्त्वा देहं दिवं गतः शमीगर्भगतो दुःखात् औरवो दृढयो गतः शमीगर्भ इति ख्यातो जातो सौहव्यभुक्ततः अत एव शमीकाष्ठं मत्नन्ति हाग्निहोत्रिणः अथ एव शमीकाष्ठं मत्नन्ति हाग्निहोत्रिणः
शौनकोऽपि वचः श्रुत्वा गजाननसमीरितम् कृत्वा मन्दारमूलस्य मूर्तिं चारु गजाननीम् मन्दारैश्च शमीपत्रैर्दूर्वाभिश्चार्चयन्मुदा ददौ वरान् शौनकाय परितुष्टो गजाननः ततः स्वमाश्रमं यातः सर्वदा पुपूजच्च तम् गृत्समदुवाच तदारभ्य शमीतस्य गणेशस्य प्रियाभवत् इति ते सर्वमाख्यातं पुनश्च कथयामि ते इति ते सर्वमाख्यातं पुनश्च कथयामि ते इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरित्रे शमीमन्दारप्रशंसा नाम 35 अध्यायः।